चतुष्टय्य आपो गृह्णाति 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 चत्वारि वा अपागुं रूपाणि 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 मेघो भुज्यतु मेघो भुज्यतु मेघो भुज्यतु मेघो भुज्यतु मेघो भुज्यतु स्तनयित्तुलवृष्टिः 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 तान्येवावरुन्धे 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 आतपति पश्चागृह्णाति आतपति पश्चागृह्णाति आतपति पश्चागृह्णाति आतपति पश्चागृह्णाति आतपति पश्चागृह्णाति ताः पुरस्तारुपदधाति ताः पुरस्तारुपदधाति ताः पुरस्तारुपदधाति ताः पुरस्तारुपदधाति ताः पुरस्तारुपदधाति एतावै ब्रह्मवर्चस्य आपः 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 उभत एव ब्रह्मवर्चसमवरुन्धे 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 तस्मान्मुखतो ब्रह्मवर्चसितरः तस्मान्मुखतो ब्रह्मवर्चसितरः तस्मान्मुखतो ब्रह्मवर्चसितरः तस्मान्मुखतो ब्रह्मवर्चसितरः तस्मान्मुखतो ब्रह्मवर्चसितरः